कार्पण्यदोष उपहत स्वभावः पृच्छामि तं धर्मसम्मूढचेतः यश्रेयसन्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं सदिमं तां प्रपन्नम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्ति धीरस्तत्र न मुह्यति न जायते म्रियते वा कदाचिन् नायं भूता भविता वा न भूयः अजो नित्यं शाश्वतयं पुराणं न हन्यते हन्यमाने शरीरे भोगैश्वर्यप्रसक्तानां तया अपहृतचेतसां व्यवसायात्मिका बुद्धिः समादो न विधीयते प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारो विमूढ आत्मा कर्ताहम् इति मन्यते एवं परम्परा प्राप्तम् इमं राजर्षयो विदः सकालेन इह महता योगनष्ट परन्तप परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं जो वेत्ति तत्ततः त्यक्ता देहं पुनः जन्म नैति मामिति सोऽर्जुन तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः जहि संस्पर्शजा भोगा दुःखजनय एव ते अध्यन्तवन्तकुन्तेय न तेषु रमते बुधः भोक्तारं जगतपश्यं सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञाता मां शान्तिमृच्छति योगिनाम् अपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् व्रजते यो मां समे युक्ततमो मतः।